सर्वेभ्यो नमः। संस्कृतभाषायाम् उपनिबद्धाः बहवः ग्रन्थाः मया एषमः सद्यः अधिगताः। तेषु केचन मौलिकग्रन्थाः सन्ति, केचन अनुदिताः ग्रन्थाः सन्ति। सर्वेषां ग्रन्थानाम् आद्यन्तम् अध्ययनम् अहं कर्तुं नैव शक्नोमि। क्वचित् कश्चन ग्रन्थः मया प्रतिपङ्क्ति प्रतिपृष्ठं पठ्यते वा पठ्यते। अपरे बहवः तादृशाः ग्रन्थाः सन्ति येषां पृष्ठपरिवर्तनं विधाय इतस्ततो दृष्टिपातं कृत्वा अहं तान् क्वचित् स्थापयामि। किन्तु एकं पुस्तकं तादृशम् अधिगतं यत् सकृद्मया हस्तयोर्गृहीतं मोक्तुं वाञ्छा न जायते स्म। एतादृशं पुस्तकं वर्तते, अत्यन्तमेव रमणीयं रोचकं च वर्तते। एकवारं पठनम् आरब्धम्, एकस्मिन्नेव उपवेशने समाप्नुयाम् इति पाठकस्य इच्छा भवति। साहित्ये दत्तरुचेः पाठकस्य एतादृशी इच्छा क्वचित् जायेत। अहं तु तथा कर्तुं नैव प्राभवम् कार्यव्यापृतत्वात्, किन्तु बहुषु उपवेशनेषु केषुचित् दिनेषु मया आद्यन्तं पुस्तकमिदं पठितम्। एतत् पुस्तकं वर्तते चन्द्रप्रभेति उपन्यासः। प्रणेता वर्तते निरञ्जनमिश्रः। निरञ्जनमिश्रः प्रतिष्ठितः साहित्यकारः वर्तते। महाकाव्यद्वयी एतस्य पूर्वं प्रकाशिता वर्तते। मयापि एतस्य विषये महाकाव्यद्वयोः एतस्य महाकाव्यद्वयं यदेतस्य वर्तते तद्विषये मया चर्चा कृता वर्तते। एतत् नवीनं पुस्तकम् उपन्यासः एतस्य वर्तते। 2020-तमे वर्षे प्रकाशितम्। अहं तु गतमास एव एतत् प्राप्तवान्। राष्ट्रीयसंस्कृतसाहित्यकेन्द्रं जयपुरात् एतत् पुस्तकं प्रकाशितं। प्रकाशकस्य सङ्केतमपि पठामि। राष्ट्रीयसंस्कृतसाहित्यकेन्द्र 20-द्विशतं 222 सरस्वती सदनम, बिहारी जी की गली, सांखियों का रास्ता, किशन पोल बाजार, जयपुरम 3020001 इति पिन कोड संख्या वर्तते। 300 रूप्यकाणि मूल्यम् एतस्य पुस्तकस्य वर्तते। भारतीय साहित्ये इतरभाषासु अन्यासु भाषासु उपन्यास साहित्यं यादृशीं काष्ठाम् अधिरोहति, तादृशीं काष्ठां संस्कृते ये उपन्यासाः प्रणीयन्ते ते नैव आरोहन्ति। केचन उपन्यासाः संस्कृतभाषायां सन्ति, किन्तु उपन्याससाहित्यं किञ्चित् पृष्ठवर्ती वर्तते। तथा साहित्यं गद्ये संस्कृतस्य किञ्चित् पृष्ठलग्नं पृष्ठानुधावनं कुर्वदास्ते संस्कृतभाषायाः। स्वल्पा एव उपन्यासकाराः सन्ति। तैरपि ये उपन्यासाः प्रणीताः ते तादृशीं कोटिं नैव अवगाहन्ते यादृशीं कोटिं रवीन्द्रनाथ टैगोर, शरच्चंद्र, प्रेमचंद्र, ताराशंकर बंद्योपाध्याय, महाश्वेता देवी, आशापूर्णा देवी, प्रेमचंद प्रभृतीनां हिंदी बांग्ला भाषाणां श्रेष्ठ साहित्यकाराणाम् उपन्यासाः अधिरोहन्ति। निरञ्जनमिश्रेण प्रयासः कृतः, लघु उपन्यासः तेन सृष्टः। एतावान् रोचकः अयम् उपन्यासः वर्तते यद् रहस्य रोमांच गुम्फितं वस्तु आद्यन्तम् अत्र अनुस्यूतं, कल्पनाप्रवणतया कल्पनाशीलतया तद्विन्यस्तं, ग्रामजीवनस्य साधुचित्रणं कृतं, यथार्थचित्रणं कृतं, विश्वसनीयतां प्रापितं। यद्यपि अतर्कोपनताः घटनाः घटन्ति, किन्तु अन्ते तत्सर्वं विश्वसनीयतां प्राप्नोति। रहस्यानि उन्मीलन्ति, रहस्यभाण्डोद्भेदः जायते। कथावस्तु तु एतादृशं वर्तते यत् चन्द्रप्रभा नाम्नी काचन युवती, ग्रामयुवती स्वसखीभिः समं वनविहाराय गच्छति। प्रायः वनविहाराय एताः सख्यः गच्छन्ति। चन्द्रप्रभा वर्तते, रागिणी, यामिनी, तेजस्विनी इत्याद्याः भव्याः सख्यः सन्ति। वनविहाराय ग्रामनिकटं ताः यान्ति। एकदा वनान्तराले कश्चन व्याघ्रः सझम्पम्
उत्कूर्द्य चन्द्रप्रभाम् आक्रामति। सर्वाः सख्यः भयवशाच्चीत्कुर्वत्यः पलायन्ते। अनन्तरं धावित्वा तः ग्रामम् आगच्छन्ति। ग्रामजनेभ्यो निवेदयन्ति, विज्ञापयन्ति यत् चन्द्रप्रभा केनापि व्याघ्रेण आक्रान्ता। ग्रामजनाः अन्वेषणाय गच्छन्ति। चन्द्रप्रभायाः लोपः जायते। कुत्र गता, किं तस्य सञ्जातम् इति न ज्ञायते। ग्रामीणाः चिन्तयन्ति यत् चन्द्रप्रभा व्याघ्रेण भक्षिता, तस्याः शवोऽपि न प्राप्यते, सा भूतनी जाता इति निरञ्जनमिश्रः लिखति। क्वचित् क्वचित् आधुनिकभाषाणां शब्दान् अयं प्रयुङ्क्ते। भूतनी शब्दः संस्कृते साधुर्वर्तते वा न वा इति अन्यः प्रश्नः, किन्तु विकल्पः कः? भाषासु भूतनी प्रेतनी इत्यादि शब्दाः प्रयुज्यन्ते। भूता जाता इति यदि उच्येत तर्हि न तथा प्रतीतिर्जायेत। अतएव भूतनी जाता इत्येव तेन कथाकारेण लिखितम्। ग्रामजनाः भूतनी अत्र सञ्चरति इति मन्यन्ते। ग्रामे अनिष्टात् अनन्तरम् अपरम् अनिष्टं जायते। बह्व्यः तादृश्यः घटनाः भवन्ति। ग्रामीणाः चिन्तिताः भवन्ति यत् भूतन्याः प्रकोपात् एतत् सर्वं जायते। एकदा रागिनी इति सख्युः नाम लिखितं। रागिणी इति न लिखितं। भाषायां, ग्रामभाषायां रागिनी इत्येव जनाः कथयन्ति इति कृत्वा एकदा या सखी वर्तते चन्द्रप्रभाया रागिनी, सा अत्यन्तमेव विकला, चन्द्रप्रभाया स्मृतिभिः बाधिता, केनापि देवेन प्रेरिता तदेव स्थलं प्रति याति यस्मिन् स्थले व्याघ्रेण आक्रान्ता चन्द्रप्रभा विलुप्ता। सहसा चन्द्रप्रभा आविर्भवति तत्पुरतः। सा तु भयस्तब्धा जायते। सा चिन्तयति यत् अयं भूतन्याः विग्रहो वर्तते मत्पुरः। चन्द्रप्रभा ताम् आह्वयति, आकुलम् आह्वयति, सा पलायते। किन्तु अनन्तरं चिन्तयति यत् चन्द्रप्रभायाः एव अयं स्वरः वर्तते। चन्द्रप्रभा माम् आह्वयति, चन्द्रप्रभा वारं वारं तां कालयति, आह्वयति। कथञ्चित् साहसं सञ्चित्य रागिनी गच्छति। सत्यं चन्द्रप्रभा वर्तते। चन्द्रप्रभा जीविता वर्तते। कथं जीविता, केन रक्षिता इति सर्वं रहस्यं शनैः शनैः उन्मीलति। कश्चन युवकः वर्तते दिगम्बरो नाम। वनान्तराले गहने वने कुत्रचित् निवसति। आदौ तु सर्वं रहस्यं प्रतीयते एतत् कथं भवितुमर्हति। किन्तु यदा उपन्यासः अग्रे अग्रे पठ्यते तदा रहस्यस्य पटलानि विच्छिन्नानि शनैः शनैः भवन्ति। सर्वं विश्वसनीयं सञ्जायते। ग्रामे किञ्चित् दुश्चक्रं प्रवर्तते, दुरभिसन्धिः प्रवर्तते। राजनीतिः दूषिता तत्र प्रविष्टा वर्तते। ग्रामसभायाः निर्वाचने सरपञ्च पदावगाहनाय कश्चन युवकः राकेशो नाम महत्वाकाङ्क्षावशात् अत्यन्तमेव अनुचितम् आचरणं करोति। सुरां पाययति ग्रामयुवकान्। एतादृशः दुरभिसन्धिः ग्रामे शनैः शनैः वर्धते। तेन अनर्थकर्यः घटनाः जायन्ते। ग्रामीणाश्चिन्तयन्ति यत् भूतनी बाधा इयं वर्तते। किन्तु इदानीं रागिणी विश्वासं नीता यत् चन्द्रप्रभा तु जीवति। अन्याः तस्याः सख्यः सन्ति। ताः अपि असौ प्रत्याययति यत् चन्द्रप्रभा नैव मृता। चन्द्रप्रभा क्वचित् क्वचित् गुप्तवेषेण ग्रामे आगत्य यत् किमपि घटनाचक्रं ग्रामे प्रवर्तते तत् घटनाचक्रं शीलयति। ग्रामस्य रक्षायै युवती दलं सन्नह्यते। अत्र युवतीनां या प्रज्ञा वर्तते तासां साहसः, कार्मण्यं साधु अत्र चित्रितं। हासपरिहासः तेषां, यौवनसुलभ कौतुकं तेषां बालोचिताः क्रीडाः इत्यपि साधु चित्रितं। किन्तु ग्रामरक्षायै बद्धपरिकराः युवत्यः कथं पुरुषाणां यः दम्भः वर्तते, स्वार्थलीलायितं वर्तते, तस्य दुश्चक्रम् उद्भेदं नीयते एताभिर्युवतीभिः इति काचन कथा अत्र निबद्धा वर्तते।
पाठं पाठं चकितं जायते चित्तम् इति निरञ्जनमिश्रः सर्वथा साधु आधारः वर्तते एतस्य उपन्यासस्य प्रणयनाय। द्वितीयं यत् पुस्तकं वर्तते तत् अरुणरञ्जनमिश्र प्रणीतं काव्यसङ्कलनं वर्तते। काव्यसङ्कलनं कज्जलसूर्ये अर्धदृश्या इति संज्ञप्तं वर्तते। प्रणेता अरुणरञ्जनमिश्रः प्रतिष्ठितः कविर्वर्तते। संस्कृतभाषायाः साहित्य अकादमी पुरस्कारम् अयं लब्धवान्। 4 काव्यसङ्कलनानि इतः पूर्वम् एतस्य प्रकाशितानि। तेषां विषये क्वचित् क्वचित् मयापि पूर्वं चर्चा विहिता। विशिष्य जवाधर मन्मय रेखासु इति यत् काव्यसङ्कलनम् एतस्य 1800-द्विसहस्रतमे वर्षे प्रकाशितं। तद्विषये मया अस्यामेव धारावाहिन्यां नूतनप्रकाशनशृङ्खलायां वक्तव्यं प्रदत्तं। जवाधर मन्मय रेखासु इति काव्यसङ्कलनं तदनन्तरं नेत्रप्रान्ते निस्पन्दसमयः इति ऊनविंशत्युत्तर-द्विसहस्रतमे वर्षे, शून्ये मेघगानम् इति एकविंशत्युत्तर-द्विसहस्रतमे वर्षे, कारोना कम्पशतकम् इति त्रयोविंशत्युत्तर-द्विसहस्रतमे वर्षे इति एतानि 4 काव्यसङ्कलनानि इतः पूर्वम् एतस्य अरुणरञ्जनमिश्रस्य प्रकाशितानि। शनैः शनैः कामपि काष्ठाम् अधिरोहति एतदीया काव्यसाधना। अत्यन्तमेव जटिलभावबिम्बान् अयं प्रयुनक्ति। अमूर्तबिम्बानां संश्लेषं मूर्तबिम्बैः सह विदधाति। अन्तर्यात्रां बहिर्यात्रायां परिणाययति। बहिर्यात्रां च पुनरन्तरयात्रायां संक्रमयति इति काचन विचित्रैव रीतिर्वर्तते, किन्तु मनोहारिणी वर्तते रीतिः। सर्वथा अस्पृष्ट कल्पनाः एतदीये काव्ये विच्छित्तिं रचयन्ति। विचित्रम् अनुपमं काव्यलोकं निर्मान्ति। समाधिभाषा एतदीया वर्तते। वामनेन समाधिगुणस्य चर्चा कृता। अत्यन्तमेव अयोनिः अर्थः यत्र भवति, अन्यैः कविभिः अस्पृष्टाः अर्थाः यत्र अहमहमिकया प्रादुर्भवन्ति, एतादृशं काव्यं समाधिगुणसम्पन्नं काव्यं समाधौ स्थित्वा कविना क्वचित् प्रणीयते। एतादृशं काव्यम् एतदीयं प्रतिभाति। आधुनिकी उत्तराधुनिक समयस्य या काव्यरीतिर्वर्तते, उत्तराधुनिकतावादो यो वर्तते, तत्प्रभाविता सरणिरेतस्य वर्तते। ये साहित्यमीमांसकाः सन्ति, उत्तराधुनिकवाद विवेचकाः सन्ति, तैः एतदीयं काव्यं परीक्षणीयम्। काव्यसङ्कलनमिदं प्रकाशितं वर्तते। पंकजपुस्तकमन्दिर, सप्तसप्ततिः एकम, ईस्ट आजाद नगर, दिल्ली, 71/1 ईस्ट आजाद नगर, दिल्ली, 110005 एकम इति पिनकोड संख्या वर्तते। इत्येतस्मात् प्रकाशकात् पुस्तकमिदं प्रकाशितं वर्तते। मूल्यं वर्तते 95,600 रूप्यकाणि। महार्घं पुस्तकं वर्तते। काव्यमपि बहुमूल्यं वर्तते, अतएव महार्घं वर्तते मन्ये। अरुणरञ्जनमिश्रस्य कविताः सहजसाध्या नास्ति। तत्र जटिल भावानां तानं च वानं च निर्मितम्। केवलं शीर्षकाणां काव्यानां कवितानाम् अत्र यानि शीर्षकाणि सन्ति, तेषां नाम संकीर्तनेनापि क्वचित् वैशिष्ट्यं दिग्मात्रं ज्ञायेत इति कृत्वा कासाञ्चित् कवितानां शीर्षकाणि अहं पठामि। प्रभो त्वं निर्जनगृहस्य दुःखवारिपातः, चन्द्रमुखे मेघसङ्क्रमणं, तृष्णाकुलः कोकिलः शून्येतिहासः, निःशब्दा चन्द्रिका वृष्टिः। निःशब्दा इति साधु स्यात्, निःशब्दा इति मुद्रितं। ग्रहदर्पणः स्वयं विभग्नः, मेचक
इति एतादृशानि शीर्षकाणि एतदीय काव्यस्य रहस्यवादच्छाया, स्वच्छन्दतावादच्छाया, आधुनिकभाषाणां साहित्ये एतादृशाः ये वादाः सन्ति ते क्वचित् क्वचिदत्र तेषां छायाः वा अत्र लसन्ति। तुषारकिन्नरी इति कविता एका वर्तते, तस्याः अंशद्वयं पठामि। तव हासमयो देहः सहसा तुषारकिन्नरी भूत्वा छिनत्ति ममात्मनः निबिडोष्मताम्। करद्वयस्य आत्मसङ्कल्पजनितां च शान्तरेखाम् इति उष्णता निबिडा वर्तते। करद्वये आत्मसङ्कल्पजनिता शान्तरेखा खचिता वर्तते इति एतादृश्यः कल्पनाः विलसन्ति। त्वं तृषार्ततारका, त्वं नष्टनदीवालुकानां धारा, त्वं मद्देहस्यान्तमपरिणतिः इति काचन रहस्यमयी अदृश्या प्रणयिनी सम्बोध्यते कविना। एतावदेव उक्त्वा अन्यस्य पुस्तकस्य विषये इदानीं चर्चां करोति अयं जनः। दयानदी इति तृतीयं पुस्तकं मदीये करे विलसति। उडिया भाषातः अनूदितः प्रबन्धोऽयं वर्तते। मूल कविर्वर्तते गायत्रीवाला पंडा। उडिया भाषायाः प्रतिष्ठिता प्रख्याता कविर्वर्तते इयं। साहित्य अकादमी पुरस्कृता वर्तते। दयानिधि इति कविता पुस्तकस्यैव कृते साहित्य अकादमी पुरस्कारं प्राप्तवती। अत्यन्तमेव कारुणिकी कविता वर्तते दयानदी। कलिङ्गयुद्धानन्तरं यः विनाशः सञ्जातः तस्य चित्रणम् अत्र विहितं। युद्धस्य महायुद्धस्य या विभीषिका वर्तते सा अनुभवपथं प्रापिता वर्तते। करुणायाः अमन्दा मन्दाकिनी कवितायाम् एतस्यां प्रवहति। एतादृश्याः अस्याः कवितापुस्तकस्यास्य वा अनुवादकः वर्तते प्रतिष्ठितः साहित्यकारः विपश्चितपश्चिमः गद्यपद्यगुम्फनपटुः साहित्यशास्त्रनिष्णातः भागीरथीर्नन्दः। अस्य संस्कृते विपुलं साहित्यं वर्तते। श्रेष्ठः कथाकारः वर्तते, गद्यकारः वर्तते, काचन प्रौढिः वर्तते अस्य गद्ये पद्ये च। अनुवादाः अनेन बहवः कृताः। उडिया साहित्यस्य संस्कृते नैके अनुवादाः अनेन प्रस्तुताः सन्ति। तद्विषये पुनश्चर्चां करिष्यामि। अयं यः अनुवादः अनेन कृतः, मूलकवितायाः या भावना वर्तते सा सर्वत्र साधु अनेन रक्षिता। क्वचित् क्वचित् अत्यन्तं मार्मिकतया मूलकाव्यस्य आस्वादः अनुवादोऽयं कारयति। अनुक्तम् इति शीर्षकेण यत् पुरोवाक् वर्तते भागीरथेर्नन्दस्य वा तस्याः अंशमेकं पठामि। दयानदी एका मुद्रा, अस्या एकं पार्श्वं राज्यरक्षणम् अपरं तु राज्यजयस्य बीभत्सकामना। अस्याः मुद्रायाः राज्यरक्षणच्छविभाग उपरि भासयति च जगत्। इतरपक्षस्तु अधोमुखः कालगर्भे निलीन इव सर्वथा अनादृतः। मुद्रायाः सम्मुखभागो धौलीपर्वतशिखरमुपहसति, न तु तद्गौरवं प्रसारयति। यत्रोपविश्य सम्राट् अशोकः कलिङ्गयुद्धविभीषिकां सर्वदृशा ददर्श। अयं हि मुद्रा सम्मुखभागः स्वदुर्धर्षतया राज्यरक्षणाप्रतिमप्रतिज्ञया अगणितप्राणपातेनापि मागधाशोकस्य गर्वं खर्वी चकार। चण्डाशोकं धर्माशोकी चकार, अन्ततश्चाशोकं सशोकी चकार इति अशोकस्य शशोके परिणतिः। करुणायाः महानद्याः अजस्रः अमन्दः प्रवाहः कवितायाम् अत्र चित्रितः इति अनुवादकोऽपि अभिप्रैति। अधिकं नोक्त्वा अंशमेकम् अनुवादात् पठामि। समक्षं घोरं युद्धं निपात्यन्ते मस्तकानामुपरि मस्तकानि। अस्त्रशस्त्राणां रणत्कारैः कम्पते मेदिनी। शोणितस्रोतः प्रसरतीतस्ततः
प्रचण्डवेगेन कस्यचित् करवालः कस्यचित् वप्रः कस्यापि पाणिपादम् अङ्गुल्यो वक्षस्य कस्य पुनः विच्छिन्नश्चरणः स्फुटिता च नेत्रपुत्तलिका निपतिता इतस्ततो विक्षिप्ता ममैव प्रान्ते इति धरित्र्याः हाहाकारः इति भूमेश्चीत्कारः अत्र जो गुञ्जति अस्मिन् काव्ये एतादृशेन काव्येन युद्धस्य या विभीषिका वर्तते सा प्रत्याय्यते अनुभवं नीयते। एतादृशानां काव्यानां युद्धनिवारणाय अत्यन्तमेव अपेक्षा इदानीं जागर्ति। दयानदी इति यत् पुस्तकं वर्तते तत् साहित्याकादम्या एव प्रकाशितम्। प्रकाशनं विधाय साहित्याकादमी अत्यन्तमेव उपादेयं पुस्तकमिदम् आविष्कृतवती। त्रयोविंशत्युत्तरद्विसहस्रतमे वर्षे पुस्तकमिदं प्रकाशितं। 300 रूप्यकाणि मूल्यं पुस्तकस्यास्य वर्तते। अन्यद् यत् पुस्तकं वर्तते तदपि भागीरथी नन्दवर्येणैव अनूदितं प्रतिभाराय विरचिता याज्ञसेनी या कथा वर्तते। याज्ञसेनी इति उपन्यासो यः वर्तते तस्य पुनः प्रकाशनं जातम् इति हर्षस्य विषयः। प्रथमं संस्करणं 6 उत्तर 2000 वर्षे राष्ट्रीयसंस्कृतसंस्थानेन प्रकाशितम्। इदानीं तत् संस्थानं केन्द्रीयसंस्कृतविश्वविद्यालय इति व्यपदिश्यते। द्वितीयं संस्करणं तेन प्रकाशितं। प्रथमे संस्करणे काश्चन मुद्रणाशुद्धयः आसन्, कानिचित् संस्खलनानि आसन्, तानि अत्र परिष्कृतानि। प्रथमं संस्करणं समाप्तिं गतं। विवादास्पदमिदं पुस्तकम् अभवत्। मया अन्यत्र चर्चा विहिता। तद्विषये इदानीं नैव वच्मि, किन्तु अत्यन्तं मार्मिकी कथा वर्तते याज्ञसेनी प्रतिभारायवर्यायाः। का भाषा, के भावाः, कीदृशी तलावगाहिनी अंतस्तलान्वेषिणी मानवचित्तविकाराणां मनोभावानां मर्मान्वेषण परा एतादृशी दृष्टिर्वर्तते कथाकर्त्र्याः। तदनुरूपा अनुवादसृष्टिः भागीरथिना नन्देन अत्र विहिता। अनुवादकलायाः काचन अनुपमा समृद्धिर्दृश्यते, दरीदृश्यते। भागीरथेः नन्दस्य गद्ये उरुमपि अनेन क्वचिद् रमाकान्तरथस्य काव्यम् अन्येषाम् उत्कलसाहित्यकाराणां वा रचना अनुदिता। मौलिकरचनायां यथा पाटवं प्रकटीकरोति प्रतिभा वैशिष्ट्यं विशदयति स्वकीयं, तथैव अनुवादेपि काचन गतिरस्य वर्तते, सर्वथा वर्धते भागीरथीर्नन्दः। एतावदेव उक्त्वा विरमामि। केन्द्रीयसंस्कृतविश्वविद्यालयस्य प्रकाशनम् इदं वर्तते। 300 रूप्यकाणि एतदीयं मूल्यं। पञ्चमं पुस्तकं मदीये करतले विलसति। भारतीयदर्शने प्रमाणविमर्शः इति शोधप्रबन्धः कश्चन वर्तते। महनीयः शोधप्रबन्धः वर्तते। वन्दना त्रिपाठी इति विदुषी अस्य ग्रन्थस्य प्रणेत्री वर्तते। प्रतिभाप्रकाशनं दिल्लीतः पुस्तकमिदं प्रकाशितं। मीमांसादर्शनं विशिष्य विषयः वर्तते एतस्य पुस्तकस्य। पुस्तकमिदं 23 वर्षे प्रकाशितं। 95 रूप्यकाणि मूल्यं वर्तते। बहुमूल्यं पुस्तकं वर्तते। मूल्यमपि तदनुरूपमेव स्यात्। मम भूमिका अत्र राराजते। तस्या भूमिकायाः एव अंशं पठामि, विशिष्य न वच्मि। इयं या विदुषी वर्तते आचार्या वन्दना त्रिपाठी, सा महनीय विदुषां भारतीय दर्शन पारावार पारंगतानां
अप्रतिम पंडितानाम् आचार्य वर्य बच्चूलाला अवस्थि पादानां सुयोग्या तनया वर्तते। तेषां चरण कमलार बिंदे स्थित्वा अनेन शास्त्राणि अधीतानि। स्वकीय शोध प्रबंध पूरितः। प्रभाकर मीमांसा विशिष्य विषयः वर्तते। एतस्य शोध प्रबंधस्य मया भूमिकायां यत् लिखितं तत् पठामि। ये शास्त्र जिज्ञासवः सन्ति ते अवश्यं संग्रहं कुर्वन्तु एतस्य ग्रन्थस्य। अहम् अत्र लिखामि स्वभूमिकायां पुरोवाक् इति संज्ञप्तायाम्। विदन्त्येव विद्वांसो यत् भारतीयदर्शनेषु प्रमाणविचारः इदं प्रथमतया प्रवर्तते। प्रमाणादि पदार्थानां ज्ञानान्मुक्तिरिति सूत्रयता भगवता गौतमेन प्रमाणमेव प्रथमम् उद्दिष्टम्। मानाधीनामेव सिद्धिरिति न्यायेन सर्वा प्रमेय व्यवस्था प्रमाणं प्रतिपद्यते। तत्र असन्दिग्धा विपरीतानधिगत विषय बोध साधनमिति सांख्या प्रमायः करणमिति नैयायिकाः अनधिगतार्थ गंत्रि प्रमाणमिति भाट्टमीमांसकाः अविसंवादि विज्ञानं प्रमाणमिति सौगताः अज्ञात चर तत्वार्थ निश्चायकमित्यन्ये प्रमाणलक्षणं संगिरन्ति। यथा प्रमाणलक्षणे तथैव प्रमाणभेद निरूपणेऽपि वरीवर्ति। यथा प्रमाणलक्षणे तथैव प्रमाणभेद निरूपणेऽपि वरीवर्ति मतवैविध्यम्। तथा हि प्रत्यक्षानुमानोपमान शब्दाः चत्वारि प्रमाणानीति नैयायिकाः। प्रत्यक्षानुमान शब्दास्त्रय एवेति सांख्याः। प्रत्यक्षानुमानोपमान शब्दार्थापत्यनुपलब्धयः प्रमाणानीति भाट्टाः वेदान्तिनश्च। तद्व्यतिरिक्ते संभवैतीये अपि स्वीकृत्य अष्टौ प्रमाणानीति पौराणिकाः। प्राभाकरास्तु प्रत्यक्षानुमानोपमान शब्दार्थापत्ति पंचकं प्रमाणभेद कुक्षौ व्यवस्थापयन्तः अनुभूतिमपि प्रमाणत्वेन ऊरी कुर्वन्ति। स्थितासु नाना विप्रतिपत्तिषु मीमांसकाग्रणिः प्रभाकरः सर्वसंशयोच्छेद पुरस्सरं विशिष्टामेव कामपि प्रमाण व्यवस्थां व्यदधात् वा। इयं प्रभाकरीया प्रमाणमीमांसा सविशेषम् अत्र प्रत्यपीपदत् ग्रन्थकर्त्री। किन्तु सर्वेषां दर्शनानाम् अत्र तौलनिकं तलावगाहि विवेचनं कृतं साधुवादमर्हति विदुषी एतस्य उपादेयस्य ग्रन्थस्य प्रकाशनेन संस्कृतस्य शास्त्रपरम्परा वर्धते इति वयं मन्यामहे। प्रायशः 6,300 पृष्ठानि अत्र विलसन्ति। एतस्य ग्रन्थस्य भूयः प्रचारः जायेत इति अहं कामये। चिन्तनसञ्चयः इति 6ठं पुस्तकं मदीये करतले विराजते। बालकृष्ण शर्मा प्रणेता वर्तते। साहित्यशास्त्रस्य अयमपि विद्वान् वर्तते। काव्यमपि करोति। अमन प्रकाशनं सागरतः सागरनगरस्थामन प्रकाशनात् पुस्तकमिदं प्रकाशितम्। आचार्यवर्याय कैलासपति त्रिपाठीवर्याय समर्पितं वर्तते। प्रथमं संस्करणम् एषमः प्रकाशितं 24-द्विसहस्रतमे वर्षे। अस्मिन् वर्षे प्रकाशितं। 1,000 रूप्यकाणि मूल्यं वर्तते। मूल्यं तु अधिकं वर्तते, यतोहि 200 पृष्ठानि वा प्रायः सन्ति। शोधलेखाः अनुसन्धानपराः लेखाः अत्र संकलिताः सन्ति बालकृष्णशर्मणः। तेषां लेखानां शीर्षकाणि पठामि तेनैव ज्ञायेत किं विषयवस्तु एतस्य पुस्तकस्य वर्तते। वैदिकं लोकजीवनं, वाल्मीकिरामायणे गुम्फिता पर्यावरणचेतना, संस्कृते युगावश्यकता पूर्ति संभावनाः, संस्कृतभाषायाः विश्वभाषाभिः सह सम्बन्धः, व्याकरणशास्त्राय महर्षि पतञ्जलेरवदानं, षड्दर्शनेषु लोकचिन्तनं, काव्यशास्त्रीय लोकचिन्तनं, संस्कृतसाहित्ये राष्ट्रैक्य साधनानि सूत्राणि, संस्कृतसाहित्यस्य आधुनिक प्रवृत्तयः, काव्यसाहित्यचिन्तनम् इति खण्डे संस्कृतकाव्यसाहित्ये भारतीयकलायाः सौन्दर्यस्य वा तत्त्वानि, संस्कृतकाव्यसाहित्ये पर्यावरणचेतना, संस्कृते स्तोत्रसाहित्यं, प्रबन्धकाव्ये परम्परायां मुक्तककाव्यावदानविमर्शः, वाणभट्टस्य सौन्दर्यदृष्टेः परिशीलनं, ध्वनिः काव्यस्य आत्मा उताहो काव्यविशेषः, काव्यशास्त्रपरम्परायां भोजस्यावधानम्। एवमेव राजशेखर विषये
चत्वारो लेखाः सन्ति। भूगोलविषये लेखद्वयं वर्तते। विषयाणां वैविध्यं राजते। अध्ययनस्य परिधिः विस्तीर्णो वर्तते बालकृष्ण शर्मणः। एवमेव विद्वांसो अधीतिबोधाचरणप्रचारणैः संस्कृतभारतीं समेधयन्ति इति एव उक्त्वा अत्र मया विरम्यते। भूयो भूयो धन्यवादाः।